ஸ்ரீ குருபியோ நமக. அனைவருக்கும் நமஸ்காரம். மிகவும் சக்தி வாய்ந்ததான விஷ்ணு புராணத்தில் உள்ள ஸ்ரீ மகாலட்சுமி ஸ்தோத்திரம் பாராயணம் செய்யலாம். இதை சொல்வதால் கேட்பதால் பணவரவு, பொருள் சேர்க்கை, வற்றாத நிரந்தர செல்வச் செழிப்பு உண்டாகும். லட்சுமி கட்டாட்சம் நிலைத்திடும். வீட்டில் உள்ள சுபத்தடை, தாரித்யம் விலகும். குடும்பத்தில் மகிழ்ச்சி, குதூகலம், ஒற்றுமை ஏற்படும். நாம ஸ்தோத்திரத்தை பார்க்கலாம். ஸ்ரீ மகாலட்சுமி ஸ்தோத்திரம் விஷ்ணு புராணாந்தர்கதம். श्रीगणेशाय नमः। श्रीपराशर उवाच। सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावाब्जकरां ततः। इन्द्र उवाच। नमस्ये सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षीं विष्णुवक्षस्थलस्थितां पद्मालयां पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवीं पद्मनाभप्रियामहम्। त्वं सिद्धिस्त्वं स्वदा स्वाहा सुधा त्वं लोकपावनी सन्ध्या रात्रिः प्रभा भूतिर्मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवित्वं विमुक्तिफलदायिनी आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्ये जगद्रूपैस्त्वयैतद्देवि पूरितं का त्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः अद्यास्ते देवदेवस्य योगचिन्त्यं गदाभृतः त्वया देवि परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयेदानीं समेदितं दाराः पुत्रास्तथा गार सुहृद्धान्यधनादिकं भवत्येतन्महाभागे नित्यं त्वद्वीक्षणानृणां शरीरारोग्य ऐश्वर्यम् अरिपक्षक्षयः सुखं देवि त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं त्वमम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयैतद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं मानः कोशस्तथा गोष्ठं मा गृहं मा परिच्छदम् मा शरीरं कलत्रं च त्यजेता सर्वपावनी मा पुत्रान् मा सुहृद्वर्गान् मा पशून् मा विभूषणं त्यजेता मम देवस्य विष्णोर्वक्षस्थलाश्रये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यज्यन्ते ते नरा सद्यः सन्त्यक्ता ये त्वया मले त्वयावलोकिता सद्यः शीलाद्यैरखिलैर्गुणैः कुलैश्वर्यैश्च पूज्यन्ते पुरुषा निर्गुणा अपि सश्लाघ्यः सगुणी धन्यः सकुलीनः स बुद्धिमान् सशूरः स च विक्रान्तो यस्त्वया देवि वीक्षितः सद्यो वैगुण्यमायान्ति शीलाद्या सकला गुणाः पराङ्गमुखि जगद्धात्री यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्ता गुणाञ्जिह्वापि वेदसः प्रसीद देवि पद्माक्षी मास्मांस्त्याक्षी कदाचन। श्रीपराशर उवाच। एवं श्रीसंस्तुता सम्यक् प्राह हृष्टा शतक्रतुं शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज। श्रीरुवाच। परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं वृणीष्व यस्त्विष्टो वरदाहं तवागता। इन्द्र उवाच। वरदा यदि मे देवी वरार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्यं एष मेस्तु वरः परः स्तोत्रेण यस्ततैतेन त्वां स्तोष्यत्यब्धिसम्भवे सत्त्वया न परित्याज्यो द्वितीयोऽस्तु वरो मम। श्रीरुवाच। त्रैलोक्यं त्रिदश श्रेष्ठ न सन्त्यक्ष्यामि वासव। दत्तो वरो मया यन्ते स्तोत्राराधनतुष्टया। यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः। स्तोष्यते चेन्न तस्याहं भविष्यामि पराङ्मुखी। श्रीपराशर उवाच। एवं वरं ददौ देवी देवराजाय वै पुरा। मैत्रेय श्रीर्महाभागा स्तोत्राराधनतोषिता। भृगोख्यात्यां समुत्पन्ना श्रीः पूर्वमुददेः पुनः। देवदानवयत्नेन प्रसूतामृतमन्तने। एवं यदा जगत्स्वामी देवराजो जनार्दनः। अवतारः करोत्येषा तदा श्रीस्तत्सहायिनी। पुनश्च पद्मा सम्भूता यदादित्यो भवद्धरिः। यदा च भार्गवो रामस्तदा भूद्धरणी त्वियम्। राघवत्वे भवत्सीता रुक्मिणी कृष्णजन्मनि। अन्येषु चावतारेषु विष्णोरेकानपायिनी। देवत्वे देवदेहेयं मानुषत्वे च मानुषी। विष्णोर्देहानुरूपां वै करोत्येषात्मनस्तनुम्। यश्चैत शृणुया जन्म लक्ष्म्या यश्च पठेन्नरः। श्रियो न विच्युतिस्तस्य गृहे यावत् कुलत्रयम्। पठ्यते येषु चैवर्षे गृहेषु श्रीस्तवं मुने। अलक्ष्मीः कलहादारा न तेष्वास्ते कदाचन। एतत्ते कथितं ब्रह्मन् यन्मां त्वं परिपृच्छसि। क्षीराब्धौ श्रीर्यथा जाता पूर्वं भृगुसुता सती। इति सकलविभूत्यवाप्तिहेतुः स्तुतिरियमिन्द्रमुखोद्गता हि लक्ष्म्याः। अनुदिनमिह पठ्यते नृभैर्यैर्वसति न तेषु कदाचिदप्यलक्ष्मीः। इति श्रीविष्णुपुराणे श्रीमहालक्ष्मीस्तोत्रं सम्पूर्णं। श्रीगुरुभ्यो नमः। हरिः ओम्. இதை தினமுமே பாராயணம் செய்யலாம். இந்த நன்னாளில் பாராயணம் செய்ய அலக்ஷ்மி தாரித்ரம் அனைத்தும் விலகி நிலையான வற்றாத செல்வச் செழிப்பு உண்டாகும். அனைவரும் தவறாமல் பாராயணம் செய்து பலன் பெறுவோம். நல்லதே நடக்கும். நமஸ்காரம்.